नमो नमः। श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं कूर्ममहापुराणस्य विषये आलोचनां करिष्यामः। सर्वे भवन्तः जानन्ति यत् इदं कूर्ममहापुराणं भगवान् व्यासदेवः एव अरचयत्। नारदीय महापुराणानुसारं लक्ष्मीकल्पे कूर्ममहापुराणं हरिः अवदत्। इन्द्रद्युम्नः प्रसंगे हरिः कूर्ममहापुराणम् अवोचत्। कूर्ममहापुराणे सर्वम् आहत्य 17,000 श्लोकाः सन्ति। मत्स्यमहापुराणानुसारं कूर्ममहापुराणे 18,000 श्लोकाः सन्ति। नारदीयमहापुराणानुसारं कूर्ममहापुराणे 4 संहिताः भवन्ति। तासां संहितानां नामानि इत्थं भवन्ति यथा ब्राह्मी संहिता, भगवती संहिता, सौरी संहिता, वैष्णवी संहिता इति। कूर्ममहापुराणस्य पूर्वार्धे या ब्राह्मी संहिता अस्ति तस्याः ब्राह्मी संहितायाः पूर्वोत्तर नाम्ना भागद्वयं विद्यते। इत्युक्ते ब्राह्मी संहितायाः भागद्वयम् अस्ति। प्रथमभागः पूर्वभागः, द्वितीयभागः उत्तरभागः इति। कूर्ममहापुराणस्य भगवती संहिता 5 पादेषु विभक्ता अस्ति। कूर्ममहापुराणस्य भगवती संहितां पंचपदीति नाम्न्या वदन्ति सर्वे पौराणिकाः। कूर्ममहापुराणस्य वैष्णवी संहिता 4 पादेषु विभक्ता अस्ति। कूर्ममहापुराणस्य वैष्णवी संहितां चतुष्पदीति नाम्न्या व्यपदिश्यन्ते इत्युक्ते कथयन्ति। कूर्ममहापुराणस्य ब्राह्मी संहितायां 6,000 श्लोकाः सन्ति। कूर्ममहापुराणस्य भगवती संहितायां 4,000 श्लोकाः विद्यन्ते। कूर्ममहापुराणस्य सौरी संहितायां 2,000 श्लोकाः वर्तन्ते। कूर्ममहापुराणस्य वैष्णवी संहितायां 4,000 श्लोकाः विद्यन्ते। कूर्ममहापुराणस्य 4 संहितासु सर्वम् आहत्य 16,000 श्लोकाः सन्ति। कूर्ममहापुराणस्य 4 संहितासु ब्राह्मी संहिता इदानीम् उपलभ्यते इत्युक्ते प्राप्यते। कूर्ममहापुराणस्य उत्तरार्धे सम्प्रति 46 अध्यायाः भवन्ति। कूर्ममहापुराणं हरिः इंद्रद्युम्नने
अवोचत् लक्ष्मी इंद्रद्युम्ननोः संवाद कूर्म महापुराणे अस्ति। ऋषि विष्णु संवादः कूर्म महापुराणे वर्तते। पार्वती सहस्रनाम स्तोत्रम कूर्म महापुराणे विद्यते। व्यास पांडव संवादः कूर्म महापुराणे कथितः अस्ति। कूर्म महापुराणस्य उत्तरभागे ईश्वरगीता व्यासगीता च द्वे स्तः। कूर्म महापुराणस्य ईश्वरगीतायां शिवस्य स्वरूप आध्यात्मिक ज्ञानस्य उपादेयत्वं च विद्येते। कूर्म महापुराणस्य व्यासगीतायां चतुर्णां वर्णानां आश्रमाणां धर्माणां वर्णना कृता अस्ति। कूर्म महापुराणे परमात्म शिवस्य सदाशिवत्वं प्रतिपादितं वर्तते। कूर्म महापुराण दृष्ट्या सर्वादौ शिवः वेदान् सृष्ट्वा ब्रह्मणे एव प्रायच्छत् इत्युक्ते दत्तवान्। कूर्म महापुराण दृष्ट्या शिवस्य सनातनी मूर्तिः विष्णुः भवति। कूर्म महापुराणं त्रिदेवानां ब्रह्मा विष्णु महेश्वराणाम् अभेदत्वं परिकल्पयति इत्युक्ते प्रतिपादयति। कूर्म महापुराणं देवोद्याने देवालये मूत्रपुरीषाद्युत्सर्गेभ्यः निन्दां करोति। कूर्म महापुराण दृष्ट्या शिवस्य चतस्रः शक्तयः उक्ताः सन्ति। कूर्म महापुराण दृष्ट्या शिवस्य चतस्रः शक्तयः इत्थं भवन्ति यथा शांतिशक्तिः विद्याशक्तिः प्रतिष्ठाशक्ति निवृत्तिशक्तिश्चेति। एताः चतस्रः शिवस्य शक्तयः भवन्ति। कूर्म महापुराणे शिवस्य चतुर्व्यूहत्वं प्रोक्तम्। कूर्म महापुराणे विष्णोः चतुर्व्यूहत्वम् उक्तम्। कूर्म महापुराणस्य आविर्भावकालः विक्रमपूर्व षष्ठ-सप्तम शतकयोः मध्यभागे आसीत्। कूर्म महापुराणं शैवपुराणं भवति। अद्य कूर्म महापुराणस्य विषये वयम् आलोचनां कृतवन्तः। श्वः स्कन्द महापुराणस्य विषये आलोचनां विधास्यामः। अस्मात् सर्वेभ्यः धन्यवादाः। नमो नमः।